नमस्ते प्रिय प्रेक्षकाः। अत्र वयं त्रिग्रहयोगनिरूपणमेव चर्चां कुर्मः। अत्र त्रिग्रहयोगे च प्रधानग्रहाः सर्वेपि शुभग्रहाः भवन्ति। शुभग्रहाः के भवन्ति? बुधः, गुरुः, शुक्रश्च। एतेषां शुभग्रहाणां योगे जातः नरः कीदृशः भवति, अस्य समाजे अस्य स्थानं कीदृशमस्ति, एतदेव श्लोकादस्मात् अवगन्तुं शक्यते। कल्याणवर्मा समीचीनरीत्या एव येषां त्रयाणां योगयुक्तः पुरुषस्य फलनिरूपणम् अकरोत्। सुदनु क्षपिदारिगणो नृपतिः सुभगस्तथा विपुलकीर्तिः बुधगुरुशुक्रैः सहितैः भवति नर सत्यवचनश्च। अत्र श्लोकेऽस्मिन् जातः नरः श्लोकस्य अन्तिमपादे कल्याणवर्मा विशदीकरोति, इत्थं विशदीकरोति। सः नरः सत्यवचनः भवति। ईदृश नरः, ईदृशयोगयुक्तः नरः सत्यवचनः भवति। सत्यं वचनं यस्य सः सत्यवचनः, सः धार्मिकसत्यविषयेषु निरतः भवति, सः सत्यवाक् भवति, सः सत्यमेव ब्रवीति इत्यर्थः, सः सत्यवाक् भवति इत्यर्थः। पुनः सः जनः सुदनुः भवति। सुदनुः इत्यस्य शोभनं तनुः यस्य सः, अस्य सः शोभनगात्रः भवति, सः कान्तिमान् भवति। पुनः सः नरः क्षपिदारिगणः भवति। क्षपितः अरिगणः यस्य सः क्षपिदारिगणः, सः स्वस्य शत्रून् उन्मूलनाशं करोति, स्वशत्रून् सः नाशयति इत्यर्थः। अतः शत्रुजन्यदोषात् सः सर्वदा सः संरक्षितः भवति। पुनः सः जनः नृपतिः भवति। नृन् पादि इति नृपतिः, सः रक्षकः भवति, नृणां रक्षकः भवति। राजा, अतः सः राजा भवति, राजतुल्यः भवति। सः समाजे उन्नतश्रेणिषु अस्य स्वाधीनं विद्यते। तदा एव अस्य दरिद्रान् जनान् संरक्षितुं शक्यते। सः एव राज्ञः धर्मः, अतः एव सः राजा भवति अथवा राजतुल्यश्च भवति इत्यर्थः। पुनः सः विपुलकीर्तिः भवति। विपुलकीर्तिः येन सह विपुलकीर्तिः, अस्य कीर्तेः वैपुल्यं दिगन्तरेषु एव व्याप्नोति। अत्र बुधशुक्रगुरुग्रहाणां योगे सः सङ्गीतविषये अथवा नृत्यविषये अथवा तौरित्रिकविषये अथवा शास्त्रविषये, शास्त्रीयविषयेषु साङ्केतिकविषयेषु सः अत्यन्तं तल्परः भूत्वा सः एतादृशेषु रङ्गेषु समीचीनरीत्या सः शोभते। शोभायमानस्य अस्य कीर्तिः दिगन्तरेषु व्याप्नोति इत्यर्थः। अतः एव विपुलकीर्तिः इत्यस्य पदस्य अर्थः ईदृशरीत्या व्याख्यातुं शक्यते। पुनः सः सुभगः भवति, सः सौभाग्ययुक्तः भवति इत्यर्थः। सः सुभगत्वेन स्वस्य जीवितं नयति इति अर्थः, वाच्यार्थः। अतः अत्र योगः सुयोगः भवति। त्रयाणां ग्रहाणां सुष्ठु सम्मेलने अत्यन्तं प्रशस्तनरः एव जायते। धन्यवादः।